सभानरः अनिन्द्रियावतः कुरु सर्वमाजुर्वादः गोपाय विमृषजत्ततिविधा विदुः विदुः सामानि यतो वंशे आयुत्रे रमृता सदा तस्मै ब्रह्मद ब्रह्मादात् अजुक्कीर्तिं ददां ददुः यपात्रं मधो पूर्णं दधाति मधुव्योसानीति एकदा ब्रह्मण उपहरति एकदैव यजमानायुक्तेजो दधाति ते सर्वस्य जित्ते सर्वमेव तेनाप्नोति सर्वं जयति दादा तखो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत ब्रह्मस्मच्छत्रबोधन्तु भीताः जागे कन्नो देवा अनुमदन्तु यज्ञं पश्चात् पुरस्तात् भजन्नोऽस्तु आराधिराजाय पृथग्यसाकिने नमो वै श्रवणाय कुर्महे समे कामाय कामकामाय नह्यो कामेश्वरो वै श्रवणो दधातु हे राज वै श्रवणाय